श्रीयंत्रोद्धारक हनुमति स्तोत्रम् नमामि दूतं रामस्य स्वगतं च सुरद्रुमम् श्रीमारुतात्म संभूतं विद्युत् कांचन सन्निभं पीनवृत्तं महाबाहुं सर्वशत्रु निवारणं रामप्रियतम देवं भक्ताभीष्ट प्रदायकं नानारत्न समायुक्तं कुण्डलादि विराजितं द्रातिं संलक्षणोपेतं सर्वपीठ विराजितं 63 कोटि बीज संयुक्तं द्वादशावृति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्र प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वतामास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रं 16 श्लोक संयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य स्वगतं च सुरद्रुमम् श्रीमारुतात्म संभूतं विद्युत् कांचन सन्निभं पीनवृत्तं महाबाहुं सर्वशत्रु निवारणं रामप्रियतम देवं भक्ताभीष्ट प्रदायकं नानारत्न समायुक्तं कुण्डलादि विराजितं द्रातिं संलक्षणोपेतं सर्वपीठ विराजितं 63 कोटि बीज संयुक्तं द्वादशावृति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्र प्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं
सर्वता मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रम् षोडशलोक संयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमम् श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतम देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वता मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रम् षोडशलोक संयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतम देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः
वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतम देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतम देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः
पञ्चखादेश्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभम् व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वतामास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रम् षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमम् श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63,00,000,000बीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखादेश्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभम् व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वतामास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रम् षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमम् श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63,00,000,000बीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य
दक्षिणस्थ गिरो सदा तुंगाम बोधितरंगस्य वातेन परिशोभिते नानादेश गत है सद्भक्ति सेव्यमानम नृपोत्तम है धूप दीपादि नैवेद्य है पंचखादेश शक्तितः भजामि श्री हनुमंतम हेमकांति समप्रभम व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स्वयाति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रं षोडशलोक संयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतम देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेश गत है सद्भक्तिः सेव्यमानं नृपोत्तम है धूपदीपादि नैवेद्य है पंचखादेश शक्तितः भजामि श्री हनुमन्तं हेमकांति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स्वयाति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रं षोडशलोक संयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतम देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम्
अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेश गतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादि नैवेद्यः पंचखादेश्य शक्तितः भजामि श्री हनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासा भयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स्वयाति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुगतं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतम देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्रातिंसल्लक्षणोपेतं सर्वपीठविराजितं 63,00,000,000बीजसंयुक्तं द्वादशावृत्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वाभीष्टदातारं सतां वैदृढं हवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सद्भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादि नैवेद्यः पंचखादेश्य शक्तितः भजामि श्री हनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासा भयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वतामास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स्वयाति नरकं ध्रुवम् यन्त्रोद्धारक स्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते इति श्री हनुमति स्तोत्रम्